श्रीनरसिंह ऋणमोचनस्तोत्रम् श्रीगणेशाय नमः। देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये।
वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं
नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अन्नृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अन्नृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अन्नृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं
श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं
कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये
प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अन्नृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अन्नृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अन्नृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं
नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवानां कार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैतेश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघनं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिसंस्तुतं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इदं यो पठते नित्यं ऋणमोचकसंज्ञकम्
અંદ્રણી જાયતે સદ્યો ધનમ શીઘ્રમવાપ્નુયાત. દેવાનાં કાર્યસિદ્ધ્યર્થં સભાસ્તંભ સમુદ્ભવં શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. લક્ષ્મ્યાલિંગિતવામાંગં ભક્તાનામભયપ્રદં શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. પ્રહલાદવરદં શ્રીશં દૈતેશ્વરવિદારણં શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. સ્મરણાत् સર્વપાપઘ્नं કદ્રુજં વિષનાશनं શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. અંત્રમાલાધરં શંખ ચક્રાબ્જાયુધધારિણં શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. સિંહનાદેન મહતા દિગ્દંતી ભયદાયકં શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. કોટિસૂર્યપ્રતીકાશમભિચારિકનાશनं શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. વેદાંતવેદ્યં યજ્ઞેશં બ્રહ્મરુદ્રાદિસંસ્તુतं શ્રી નૃસિંહં મહાવીરં નમામિ ઋણમુક્તયે. ઇદં યો પઠતે નિત્યં ઋણમોચક સંજ્ઞકં અંદ્રણી જાયતે સદ્યો ધનમ શીઘ્રમવાપ્નુયાત.